राम राम राम। श्रूयते वा? आं महोदय। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। येनाक्षरसमाम्नायमधिगम्य महेश्वरात्, कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः, तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं, पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः अष्टाध्यायी पारायणाभ्यासः इत्याख्यम् इमं प्रकल्पं प्रति स्वागतं व्याहरामि. So we'll be doing the Patha first and then we will have the Abhyasa. So Vihan. अथ पाणिनीय सूत्रपाठे चतुर्थाध्याये प्रथमः पादः। अथ पाणिनीय सूत्रपाठे चतुर्थाध्याये प्रथमः पादः। अथ पाणिनीय सूत्रपाठे चतुर्थाध्याये प्रथमः पादः। न्याप्रातिपदिकात् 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 न्याप् तत्र प्रकारद्वयं श्रोतव्यम्। न्याप्रातिपदिकात् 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 स्वौजसमौच्छष्टाभ्यां भिस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोऽसाङ्योः सुप् स्वौजसमौच्छष्टाभ्यां भिस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोऽसाङ्योः सुप् स्वौजसमौच्छष्टाभ्यां भिस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोऽसाङ्योः सुप् स्त्रियाम् अजात्यतष्टाप् अजाद्यतष्टाप् ऋन्नेभ्यो ङीप् ऋन्नेभ्यो ङीप् उगितश्च वनोरच पादोन्यतरस्याम् ताभृचि न षट्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः डाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढाणं द्वयसज्दघ्नं मात्रच्तयप्ठक्ठं कङ्क्वरपः यङश्च प्राचांस्फतद्धितः सर्वत्र लोहितादिकतन्तेभ्यः
सर्वत्र लोहितादिकदन्तेभ्यः कौरव्यमाण्डूकाभ्याञ्च कौरव्यमाण्डूकाभ्याञ्च वयसि प्रथमे वयसि प्रथमे द्विगोः द्विगोः अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि काण्डान्तात् क्षेत्रे काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेन्यतरस्याम् पुरुषात् प्रमाणेन्यतरस्याम् बहुव्रीहेरूधसोमीष् बहुव्रीहेरूधसोङीष् सङ्ख्याव्ययादेर्ङीप् सङ्ख्याव्ययादेर्ङीप् दामहायनान्ताच्च दामहायनान्ताच्च अन उपधालोऽपि नोऽन्यतरस्याम् अन उपधालोऽपि नित्यं संज्ञाच्छन्दसोः नित्यं संज्ञाछन्दसोः केवलमामकभागधेयपापापरसमानाट्यकृतसुमङ्गलभेषजाच्च केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजाच्च केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजाच्च रात्रेश्चाजसौ रात्रेश्चाजसौ अन्तर्वत्पतिवतोर्नुक् अन्तर्वत्पतिवतोर्नुक् पत्युर्नो यज्ञसंयोगे कुसिदानामुदात्तः मनोरौवा वर्णादनुदात्तात्तोपधात्तो क्षम्यताम् पुनः वदतु पत्युर्नो यज्ञसंयोगे विभाषासपूर्वस्य नित्यं सपत्न्यादिषु पूतक्रतोरै च वृषाकप्यग्निकुसितकुसिदानामुदात्तः मनोरौवा So in the previous sutra, the 37th sutra, some of you had asked about Vrishakapyagni Kusidanam. So in many books it is given as Kusidanam, but according to the commentaries it is Kusidanam only. So we can stick with Kusidanam, Hraswa. It is not Kusida, but there is another word Kusida also. Some have taken that, but we will stick with Kusidanam. Vrishakapyagni Kusita Kusidanam Udatta. Manorauva Varnadanudattattopadhatto naha
अन्यतोपधात्तो नः अन्यतोङीष् अन्यतोङीष षिद्गौरादिभ्यश्च षिद्गौरादिभ्यश्च जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबराद्भृत्यमत्रावपना कृत्रिमाश्राणा स्थौल्यवर्णनाच्छादनायो विकारमैथुनेच्छा केशवेशेषु जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबरात् वृत्यमत्रावपना कृत्रिमाश्राणास्थौल्यवर्णानाच्छादना यो विकारमैथुनेच्छा केशवेशेषु जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबरात् वृत्यमत्रावपना कृत्रिमाश्राणास्थौल्यवर्णानाच्छादना यो विकारमैथुनेच्छा केशवेशेषु शोणात् प्राचाम् शोणात् प्राचाम् वोतो गुणवचनात् वोतो गुणवचनात् बह्वादिभ्यश्च बह्वादिभ्यश्च नित्यं छन्दसि नित्यं छन्दसि भुवश्च भुवश्च पुण्योगादाख्यायाम् पुण्योगादाख्यायाम् इन्द्रवरुणभवशर्परुद्रमृडहिमारण्ययवयवनमातुलाचार्याणामानुक् इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवनमातुलाचार्याणाम् क्रीतात् कर्णपूर्वा क्रीतात् तादल्पाख्यायाम् क्तादल्पाख्यायाम् बहुव्रीहेश्चान्तोदात्तात् बहुव्रीहेश्चान्तोदात्तात् अस्वाङ्गपूर्वपदात्वा अस्वाङ्गपूर्वपदात्वा स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नक्रोडादिबह्वचः नक्रोडादिबह्वचः सहनं विद्यमानपूर्वाच्च सहनञ्विद्यमानपूर्वाच्च नखमुखात् संज्ञायाम् नखमुखात् दीर्घजिह्वी चच्छन्दसि दीर्घजिह्वी च दिक्पूर्वपदान्नीप् दिक्पूर्वपदान्नीप् वाहः वाहः सख्यशिश्वीति भाषायाम्
सख्यशिश्वीति भाषायां सख्यशिश्वीति भाषायां जातेरस्त्रीविषयादयोपधात् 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 फलमूलवालोत्तरपदाच्च पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च इतो मनुष्यजातेः इतो मनुष्यजातेः ऊतः ऊमुतः बाह्वन्तात् संज्ञायाम् बाह्वन्तात् संज्ञायाम् पङ्गोश्च पङ्गोश्च उरुत्तरपदादौ पम्ये ऊरूत्तरपदादौ पम्ये एकं क्षणम् उदूत्तर इति मन्ये एकं क्षणं पश्यामि ऊरूत्तर मया दोषः उक्तः क्षम्यताम् संहितशफलक्षणवामादेश्च संहितशफलक्षणवामादेश्च कद्रुकमण्डल्वोश्छन्दसि कद्रुकमण्डल्वोश्छन्दसि संज्ञायाम् शार्ङ्गरवाद्ययोङीन् यङश्चाप् आवट्याच्च तद्धिताः यूनस्तिः गुरूपोत्तमयोष्यङ्गोत्रे गोत्रावयवात् क्रौड्यादिभ्यश्च दैवयज्ञिशौचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम् दैवयज्ञिशौचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम् एतावदेव कृतं किल आमण्ण अस्तु धन्यवादाः now we will have the practice session. Those who would like to chant, kindly raise your hand. First, has anyone memorized? I know that Sri Vidya has memorized. First, I will lower everyone's hands. Those who have memorized, first we will start with them. Just a minute. Abhirami, have you memorized? वदतु 41 sutta. 40. Okay. Tell from 1 to 20.
ज्ञाप्रातिपदिकात् स्वौ च समुच्छष्टाभ्याम्भ्यस्नेभ्याम्भ्यस्नसिभ्याम्भ्यस्नसोऽसां ञोऽसुप् स्त्रियाम् अजाड्य दष्टाप् ऋन्नेभ्यो ङीप् उगितश्च वनोरथ पादोऽन्यतरस्यां तावृचि नषत्स्वस्तादिभ्यः मनः अनो बहुव्रीहेः दाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् तिड्ढाणिङ् द्वयसच् दग्धैमात्सच् ठक्टैङ्कैङ्क्वदपः येश्च प्राचां स्फतद्धितः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे अस्तु द्विगोः इति उक्त्वा विरन्तुं शक्यते। अस्तु धन्यवादाः सम्यक् उक्तं। Can I say Next, from 21 to 40? Arun Kumar. Arun Kumar Modi. Okay, Modi. Have you memorized, Modi? I memorized Arun up Kumar to Modi. 60. Up to 60 I have Up to memorized. 60. Okay. So next you can tell 21 to 40. Okay. 1 second. द्विगोः अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेन्यतरस्यां बहुव्रीहेरूधसोङीष् संख्याव्ययादेर्ङीप् दामहायणान्ता च एकं क्षणं महोदय, एकं क्षणं. Can you tell the 24th sutra Purushat again? पुरुषात् प्रमाणेन्यतरस्याम् Okay. बहुव्रीहेरूधसोङीष् संख्याव्ययादेर्ङीप् दामहायणान्ता च अनौपधालोपिनोऽन्यतरस्याम् नित्यं संज्ञाच्छन्दसोः केवलमामकभागधेयपापापरसमानाद्यकृतसुमङ्गलभेषजा च रात्रेश्चाजसौ अन्तर्वत्पतिवतोर्नुक् पत्युर्नो यज्ञसंयोगे विभाषा सपूर्वस्य नित्यं सपत्न्यादिषु पूतक्रतोरै च वृषाकप्यग्निकुशिदानामनुदात्तः वृषाकप्यग्निकुशितकुशिदानामुदात्तः मनोरौ वा वर्णातनुदात्तात्तोपधात्तो नः अन्यतोङीष् षिद्गौरादिभ्यश्च धन्यवादः. श्रीविद्या. राम राम राम. राम. षिद्गौरादिभ्यश्च प्रीवियस् सूत्र. षिद्गौरादिभ्यश्च जानपदगुण्डगोणस्थलभाजनाग कालनीलकुशकामुककवराद्वृत्यमत्रावपना कृत्रिमाश्राणास्थौल्यवर्णानाच्छादन अयोविकारमैथुनेच्छा केशवेशेषु पुनः जानपद जानपदगुण्डगोणस्थलभाजनागकालनील कुशकामुककवराद्वृत्यमत्रावपना Vritya. That ya should be heard properly. वृत्यमत्रावपना कृत्रिमाश्राणास्थौल्यवर्णानाच्छादनायो विकार वर्णानाच्छादन. यो विकार मैथुनेच्छा केशवेशेषु There don't split it as ayo vikara. Varnanachadanayo vikara. Okay.
Tell the sutra again. Janapada. जानपद गुण्डगोण स्थल भाजनाग काल नील कुश कामुक कबराद् वृत्यमत्रावपना Vritya. कृत्रिम Tya. That tya is not heard properly. Vritya. वृत्यमत्रावपना कृत्रिमाश्राणा स्थौल्यवर्णानाच्छादनायो विकार मैथुनेच्छा केशवेशेषु शोणात् प्राचां मोतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुण भव शर्व रुद्र मृड हिमारण्य यवयवनमातुलाचार्याणामानुक् क्रीतात् करणपूर्वात् क्तादल्पाख्यायाम् बहुव्रीहेश्चान्तोदात्तात् अस्माङ्गपूर्वपदाद्वा स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नक्रोडादिबह्वचः सह नैविद्यमानपूर्वाच्च Again. Saha. सह नैविद्यमानपूर्वाच्च Tell again. सह नैविद्यमानपूर्वाच्च नखन् Tell cha cha ja jhanya. च जझन्य Now tell sahanang. सह नैविद्यमानपूर्वाच्च Okay. नखमुखात् संज्ञायाम् दीर्घजिह्वे च छन्दसि दिक्पूर्वपदान्ये Vaha. Uttam. वाहः सख्यशिष्टि Dhanyawad. Samyak uttam. Now those who would like to chant seeing the script, kindly raise your hands. Devavrata. Yes, Devavrata, Mahodaya. are you memorizing? I have to, Mahodaya. So you have not yet started, is it? Yes, Mahodaya. Okay. Kindly start. At least by this weekend, try to complete. Okay, Mahodaya. Okay. Continue. Ma'am, sir, from 61, sir. 61. Vahaha. Okay, Mahodaya. वाहः सख्यशिश्वीति भाषायां जातेरस्त्रीविषयादयोपधात् पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च हितो मनुष्यजातेः हितो मनुष्यजातेः. हितो मनुष्यजातेः ऊतः बाह्वन्तात् संज्ञायाम् पंगोश्च ऊरुत्तरपदादौपम्ये संहति वामादेश्च कद्रूकमण्डल्वोश्छन्दसि संज्ञायां शार्ङ्गरवाद्यङोङीन् यङश्चाप आवट्याच्च तद्धिताः योनस्तिः अणिन्योरनार्षयोर्गुरूपोत्तमयोष्यङ्गोत्रे गोत्रावयवात् प्रौढ्यादिभ्यश्च अस्तु. देव धन्यवादः. धन्यवादः महोदय. धन्यवादः. धन्यवादः. भारती भगिनी. नमस्कारः महोदय. नमस्कारः. Um, 81. Oh, sorry. Only till 80 we have done, right? You can start from first sutra. अस्तु महोदय. अथ चतुर्थाध्याये प्रथमः पादः
ज्ञाप्रातिपदिकात् रौजसमौटषष्ठाभ्यां भिस्ङेभ्यां ह्यस्ङसिभ्यां ह्यस्ङसोसां सुपु त्रियाम् अजद्यतष्टाप् तृण्णेभ्यो ङीप् उगितश्च वनोरच पादोऽन्यतरस्यां तावृचि न षट्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः लाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढाणैद्वयसजिदग्नै मात्रस्ततयः पुठक्ठैकैक्वरपः ययश्च प्राचामिष्फतद्धितः सर्वत्र लोहितादिकतं तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे अलम् द्विगो अलमलं धन्यवादाः महोदय। धन्यवादाः। नेक्स्ट अनुराधा भगिनी। नमस्कार आचार्य। नमस्ते। द्विगोः अपरिमाणभिस्ताचितकं कम्बल्लेभ्यो न तद्धितलुकी काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेन्यतरस्यां बहुव्रीहे रूधसोणीष् संख्या व्ययादेर्णी दामहायन्तान्ताच्च दामहायनान्ताच्च अनौपधालोपिनोऽन्यतरस्याम् उपरि करोतु आचार्य। नित्यं संज्ञा छन्दसोः केवलमामकभागधेय पापा परसमानार्य कृतसुमङ्गलभेषजाच्च रात्रेश्चाजसौ अन्तर्वत्पतिवतोर्नुक् पत्युर्नो यज्ञसंयोगे विभाषा स पूर्वस्य नित्यं सपत्न्यादिषु पूतक्रतौरैच वृषाकप्यग्निकुसिदानामुदात्तः मनोरौवा वर्णादनुदात्तातोपधात्तो नः अन्यतोणीष्। सम्यक् वा? सम्यक् भगिनी। स्थापयामि आचार्य, स्थापयामि। धन्यवादः। हाँ, धन्यवादः। धन्यवादाः। नेक्स्ट सुब्बलक्ष्मी भगिनी। नमस्कारः आचार्य। नमस्ते। षिद्गौरादिभ्यश्च जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबराद्वृत्यमत्रावपना कृत्रिमाश्राणास्तौल्यवर्णानाच्छादनायो विकारमैथुनेच्छा केशवेशेषु शोणात् प्राचां वोतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुणभवशर्वरुद्रमृड यवनमातुलाचार्याणामानुक् क्रीतात् करणपूर्वात् क्तादल्पाख्यायां बहुव्रीहेश्चान्तोदात्तात् अस्वाङ्गपूर्वपदाद्वा सर्जनादसंयोगोपधात् नासिकोदरौष्टजङ्घादन्तकर्णशृङ्गाच्च नक्रोडादिबह्वचः सहनन्विद्यमानपूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दिक्पूर्वपदान्नीप् वाहः सख्यशिश्वीति भाषायां जातेरस्त्रीविषयादयो। धन्यवादः आचार्य। धन्यवादाः। सुजाता भगिनी। नमस्ते महोदय। नमस्ते। वाहः सख्यशिश्वीति भाषायां जातेरस्त्रीविषयादयोपधात् पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च इतो मनुष्यजातेः ऊमुतः बाह्वन्तात् संज्ञायां पङ्गोश्च ऊरुत्तरपदादौपम्ये
संहितशपलक्षणवामादेश्च उपरि करोतु महोदय। हाँ, कद्रुकमण्डलोश्छन्दसि संज्ञायां शार्ङ्गरवाद्ययोङीन् शङश्चाप् आवट्याश्च यङश्चाप् आवट्याच्छ तद्दिताः यूनस्तिः अणियोरनार्षयोर्गुरूपोत्तमयोः शङ्गोत्रे गोत्रावयवात् क्रौड्यादिभ्यश्च दैवयज्ञिशौचि वृक्षिसात्यमुग्रिकाण्टे विद्धिभ्योऽन्यतरस्याम् पुनः वदतु भगिनि। दैवयज्ञिशौचि वृक्षिसात्यमुग्रिकाण्टे विद्धिभ्योऽन्यतरस्याम्। काण्ठे ठ महाप्राणः सम्यक् न श्रुतः। दैवयज्ञिशौचि वृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम्। सम्यक् उक्तं, धन्यवादाः। धन्यवादः। नेक्स्ट् रामकृष्ण महोदय। रामकृष्ण महोदय, रामकृष्ण's iPhone। रामकृष्ण महोदय। नमस्कारः। नमस्कारः। प्रथमसूत्रात् प्रथमतः 20 सूत्राणि। ज्ञाप्रातिपदिकात् सोजसमोच्छष्टाभ्यां भिस्नेभ्यां ह्यस्न्यसिभ्यां ह्यस्न्यसो सांयसो सुप् सौजसमोच्छष्टाभ्यां भिस्नेभ्यां ह्यस्न्यसिभ्यां ह्यस्न्यसो सांयस ताभ्यां भिस् ङेभ्यां भ्यस्। सौजसमोच्छष्टाभ्यां भिस्नेभ्यां ह्यस्न्यसिभ्यां ह्यस्न्यसो You are telling this for all. ताभ्यां भिस् ङेभ्यां भ्यस् ङसिभ्यां भ्यस्। Okay. सौजसमोच्छष्टाभ्यां भिस्नेभ्यां ह्यस्न्यसिभ्यां ह्यस्न्यसो सांयो सुप् स्त्रियाम् अजाद्यतष्टाप् वृन्नेभ्यो ङीप् उगितश्च वनोरच पादोऽन्यतरस्यां ताभृचि न षट्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः दाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् तिड्ढाणन्द्वय सज्दघ्नन् मात्रच्तयठक्ठं कण्क्वरपः तिड्ढाणाद्वय द्वयसज्दघ्नन् मात्रच्तयठक्ठं कण्क्वरपः ययश्च प्राचांस्फतद्धितः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे द्विगोः अलमलं महोदय। नमस्कारः। धन्यवादाः। श्यामल। नमस्ते महोदय। नमस्कारः। द्विगोः अपरिमाणविस्ताचित कम्बल्येभ्यो न तद्दितलुकि काण्डान्ताक्षेत्रे पुरुषात् प्रमाणेन्यतरस्यां बहुव्रीहेरुद्धसो ङीप् संख्या व्ययादेर्ङीप्
दामहायनान्तश्च दामहायनान्ताच्च दामहायनान्ताच्च अन उपधालोपिनोऽन्यतरस्यां नित्यं संज्ञा छन्दसोः केवल केवलमामकभागधेय पापा समानार्कृत सुमंगल समानार्यकृत समानार्यकृत सुमंगल भेषजाच्च रात्रेश्चाजसौ अंतर्वत् पतिवतोर्नुक् पत्युर्नो यज्ञसंयोगे विभाषा सपूर्वस्य नित्यं सपत्न्यादिषु पूतक्रतोरैच वृषाकप्यग्नि कुसिदानामुदात्तः मनोरौवा वर्णादनुदात्तातोपधातो नः अन्यतो नीप शिद्गौरादिभ्यश्च अलं भगिनि धन्यवादाः धन्यवादः नेक्स्ट संदाल पद्मावती भगिनि राम राम महोदय राम राम शिद्गौरादिभ्यश्च जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककभरात् वृत्यमत्रावपना कृत्रिमाषाणास्तौल्यवर्णानाच्छादना यो विकारमैथुनेच्च केशवेशेषु क्षोणात् प्राचाम् ओतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुण भव शर्व रुद्र मृड हिमारण्य यवन मातुलाचार्याणामानुक् मातुलाचार्याणामानुक् क्रीतात् करणपूर्वात् तादल्पाख्यायां बहुव्रीहेश्चान्तोदात्तात् अश्वाङ्गपूर्वपदाद्वा स्वाङ्गाश्चोपसर्जनादसंयोगोपधात् नासिकोदरौष्टजङ्घादन्तकर्णशृङ्गाच्च न क्रोडादिबह्वच सहनन् विद्यमानपूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दिक्पूर्वपदान्नीप वाहः सख्यशिश्वीति भाषा अलं भगिनि धन्यवादाः सुब्बराव महोदय नमस्कारः महोदय नमस्कारः वाहः सख्यशिश्वीति भाषायां जातेरस्त्रीविषयादयोपधात् पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च इतो मनुष्यजातेः मुङ्गुतः बाह्वन्ताः संज्ञायां पंगोश्च ऊरोत्तरपदादौ पम्ये संहितशपलक्षणवामादेश्च स्क्रीन ऊपर करने से कद्रुकमण्डलोच्छन्दसि संज्ञायां शारङ्गरवाद्ययोनीन् यङ्गश्चाप् आवट्याच्च तद्धिताः यो नस्तिः
अनयोरनार्षयोर्गुरूपपो गुरूपोत्तमयोष्यङ्गोत्रे गोत्रावयवात् क्रौड्यादिभ्यश्च दैवयज्ञ शौचि साच्यमुग्रिकाण्टे विद्वभ्योऽन्यतरस्यां समर्थानां प्रथमाद्वा प्राग्दीव्यतोन् अश्वपत्यादिभ्यश्च महोदय we have done only till 81. ओके सर, धन्यवादः महोदय. धन्यवादाः, सम्यक् उक्तम्. नेक्स्ट भाग्यलक्ष्मी भगिनी. नमस्कारः महोदय. नमस्कारः. ज्ञाप्रातिपदिकात् सौजस्मौट् षष्ठाभ्यां विस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोसां ञोस् सुप् स्त्रियाम् अजाद्यष्टाप् अजाद्यतष्टाप् ऋन्नेभ्यो ङीप् उगितश्च वनोरच पादोऽन्यतरस्यां तावृचि न षट्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः डाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढाणञ्द्वयसज्दग्नञ् मात्रतयप्ठक्ठञ् खञ् क्वरपः यञश्च प्राचांस्फतद्दितः सर्वत्र लोहितादिकतं तेभ्यः कौरव्यमाण्डूकाभ्याञ्च वयसि प्रथमे द्विगोः अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्दितलुकि. अलम् भगिनि, धन्यवादाः. भवानी भगिनी. आं महोदय, नमस्ते. द्विगोः अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्दितलुकि काण्डान्ताक्षेत्रे पुरुषात् प्रमाणेन्यतरस्यां बहुव्रीहेरुदसोङेष संज्ञायादेङीप् दामहायन अन अन्तात् च अन उपदो लोपि नोन्यतरस्यां नित्यं संज्ञाछन्दसो केवलमामक भागधेय पाप अपर समान आर्य कृत सुमंगल वेशजात च रात्रेश्चाजसौ अंतर्वत् पतिवतोर्नुक् पत्योर्यंग्यसंयोगे विभाषा सपूर्वस्य नित्यं सपल्यादिषु क्रतोरै च वृषाकप्यग्नि कुसिदानाम् उदात्तः मनोरौवा वर्णादनुदात्तातोपदात्तो नः अन्यतो ङीष शिद्गौरादिभ्यश्च ज्ञानपदकुण्ड गोणस्थलभाजनागकाल नीलकुशकामुक कबरात् वृत्ति अमत्र अवपन अकृत्रिम अश्राण अस्थौल्य वर्ण अनच्छादन अयोविकार मैथुनेच्छाकेशवेशेषु शोणात् प्राचां वोथो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुण भव सर्वरुद्र मृड
किमः अरण्य यव यौवन मातुल आचार्याणाम् आनुक प्रीतात् कर्णपूर्वात् ताप् ताप् ताक् ताक्तल्प आख्यायाम् तादल्पाज्ञायां बहुव्रीहेश्चान्दो दातात् अस्वाङ्गपूर्वपदाद्वा अलम् भगिनि वाङ्ग धन्यवादः महोदय धन्यवादः राघवेन्द्रराव महोदय श्रूयते वा आं अस्वाङ्गपूर्वपदाद्वा स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् नासिकोदरौष्टजङ्गादन्तकर्णशृङ्गाच्च न क्रोडादिबह्वचः सहनं विद्यमानपूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दिक्पूर्वपदान्नी वाहः सख्यशिश्वीति भाषायां जातेरस्त्रीविषयादयोपधात् पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च इतो मनुष्यजातेः ऊङ्गुतः पाह्वान्तात् संज्ञायां पङ्गोश्च ऊरूत्तरपदादौपम्ये संहितशफलक्षणवामादेश्च कद्रुकमण्डल्वोश्छन्दसि संज्ञायां शार्ङ्गरवाद्ययोङीं यङश्चाप् आवट्याच्च तद्धिताः यूनस्तिः अणियोरनार्षयोर्गुरूपोत्तमयोः शङ्गोत्रे गोत्रावयवात् क्रौड्यादिभ्यश्च दैवयज्ञिशौचिवृक्षिसात्यमुग्रिकाण्डे विद्धिभ्योऽन्यतरस्यां समर्थानां प्रथमाद्वा अलम् धन्यवादाः. With this we'll end today's session. From tomorrow we'll be starting from 81 onwards. धन्यवादाः. येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः. गोब्राह्मणेभ्यः शुभमस्तु नित्यं, लोकाः समस्ताः सुखिनो भवन्तु. धन्यवादाः.